तन्मध्यस्था महादेव्यो द्वात्रिंशच्चतयः स्मृताः नानाशस्त्रप्रहरणा गोमेधमणिभूषिताः प्रत्येकलोकवासिन्यः परिवार्य समन्ततः गोमेधकाले सन्नद्धाः पिशा स्वर्लोकवासिभिर्नित्यम् पूजिताश्चक्रबाहवः क्रोधरक्ते क्षणाभिन्दि पचच्छिन्धि दहेति च वदन्ति सततं वाचै युद्धोत्सुकहृदन्तराः एकैकस्या कामता सेना सीना महासेना वर्णनीया कथन रूपा रथा नाम नहीं वगणना वाहना नाम बचा सर्व युद्ध समारंभ स्तप्त्र देविया विराजते तासाम नामानि वक्ष्यामि पापनाशकरानि चा विद्या ह्रीं पृष्टयः प्रज्ञा कुहुस्तधा। रुद्रा वीर्या प्रभानन्दा पोषिणी बुद्धिदाशुभा कालरात्रिर्महारात्रिर्भद्रकाली कपर्धिनि का विकृतिर्दण्डिमुण्डिन्यौ सेन्दुखण्डाशिखण्डिनी विशुम्भशुम्भमधिनि महिषासुरमर्धिनि इन्द्राणि चैव रुद्राणि शङ्करार्धशरीरिणि नारीनारायिणि चैव त्रिशूलिन्यपि पालिनि अम्बिकाह्रादिनि पश्चादित्येवं शक्तय स्मृताः युद्धेतः कुपिता सदा ब्रह्माण्डनाशिनम् पराजयो न चैतासां कदाचित् क्वचिदस्तिः गोमेदकमयादग्रे स्वद्वज्रमणिनिर्मितः तस्य योजनतुङ्गौसौ गोपुरद्वारसंयुतः कपाटशृङ्गलाबद्धो नववृक्षसमुज्ज्वलः सालस्तन्मध्यभूम्यापि सर्वं हीरमयं स्मृतम् गृहाणि वीधियो रद् रद्या महामार्गाङ्गणानि च वृक्षालवालतरवासारिङ्गा अपि तादृशाः दीर्घिकासेन यो व्याप्यस्तटाकः कूपसंयुताः तत्र श्रीभुवनेश्वर्यवसन्ति परिचारिकाः एकैकालक्षदासीभिस्सेविता मदगर्विताः

तु क्षत्रधारिण्यश्चामराणां विधारिकाः नानावस्त्रधराः काश्चित् काचित् पुष्पकराम्बुजाः नानादर्शकराः काचित् काचित् कुङ्कुमलेपनं धारयन्तः कज्जलं च सिन्धूर चषकम्पराः काचिच्चित्रकनिर्मात्यः पादसंवाहनिरताः काचित्तु भूषाकारिण्यो नानाभूषाधराः पराः पुष्पभूषणनिर्मात्र्यः पुष्पशृङ्गारकारिकाः नानाविलासचतुराः बाह्य एवं विदाः पराः निबद्धपरिधानीया युवत्य सकला अपि देवी कृपाले सवसात्तुच्छी कृत जगत्रयाः एता दूत्य स्मृता देव्य श्रृंगार मदगर्विताः तासां नामानि वक्षामि श्रृणु मे नृपसत्तमा अनंगरूपा प्रथमाप्यनंग मदना परा तृतीया तु ततः सुंदरी मदनातुरा ततो भुवनवेगा सात्यधा भुवनपालिका स्यात्सर्वासिशिरानङ्गवदनानङ्गमेखला विद्युद्धामसमानङ्गः क्वणत्काञ्चि गुणान्विताः रणन्मञ्जीरचरणा बहिरं तरितस्ततः